गणानान्त्वा गणपतिकं हवामहे कविं कवीणामस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनसृण्वन् नोतिभिस्येदसादनम् ॐ यो वैदां ब्रह्मणो वेद अमृतेन वृताम्बुरे तस्मै ब्रह्मज ब्रह्मज आयुःकीर्तिं प्रजां ददुः पर्याख्य अनन्तरायाय सर्वस्तोमोदि रात्र उत्तममहर्भवति सर्वस्याख्यै सर्वस्य चित्यै सर्वमेव तेनाप्नोति सर्वं जयति शतमेव ततो वर्धमान इत्यवनिगमो भवति शतमिति शतं दीर्घमायुः शतमेनमेव शतात्मानं भवति शतमनन्दं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुष शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति साईनाथ करुणाकटाक्ष सिद्धिरस्तु श्री वेंकटेश्वर स्वामी देवता अमरेश्वर स्वामी देवता अनुग्रह प्राप्तिरस्तु स्वामी शरणं स्वामी शरणं स्वामी शरणं तिरुकला समिति।